नमो नमः। ओम भूर्भुवः स्वाहा। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यहं दुर्गे भूतिजमे स्वाहा। आसनं नमः। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यं दुर्गे भूतिजमे स्वाहा। पादासनं नमः। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यं दुर्गे भूतिजमे स्वाहा। पादे पाद्यं नमः। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यं दुर्गे भूतिजमे स्वाहा। अर्घ्य स्वाहा। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यं दुर्गे भूतिजमे स्वाहा। मुखे आचमनीयकं सदा। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यं दुर्गे भूतिजमे स्वाहा। पञ्चामृतेन स्थाने वसर। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यं दुर्गे भूतिजमे स्वाहा। शुद्धोदकेन स्थाने वसर। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यं दुर्गे भूतिजमे स्वाहा। ओम हृदयगन्धं नमः। ओम उत्तिष्ठ पुरुषे किं कपि शिवजं मे संपस्थितं यदि शक्यमशक्यं दुर्गे भूतिजमे स्वाहा। मूर्धनि पुष्पाणि बहुशः आवरण अभीष्टसिद्धि देवी शरणागत पाणिके कवचायो मा दुर्गे भवति समय स्वाहा। नित्राभिमता समय भाराय नमः, इंद्राण्यै नमः, चामुण्डायै नमः। दीपिकाय नमः, रुचिकाय नमः, रुचिकाय नमः, पराय नमः, सूक्ष्माय नमः, सूक्ष्मामृताय नमः, ज्ञानामृताय नमः, गार्हायण्यै नमः, व्यापिन्यै नमः, भाविन्यै नमः, भाविन्यै नमः, सृष्ट्यै आकृत्यै नमः, सृष्ट्यै नमः, योगाय नमः, कान्त्यै नमः, लक्ष्मीदेव्यै नमः, श्रुतिदेव्यै नमः, स्थिरादेव्यै नमः, स्थितिदेव्यै नमः, सिद्धिदेव्यै नमः, जयादेव्यै नमः, उपादेव्यै नमः, स्वस्तिदेव्यै नमः, विश्वदेव्यै नमः।